च नमो वास्तव्याय च वास्तवाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्द्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूर्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आचार्याय च लाभ्याय च नमः शिष्याय च फेण्याय च नमः श्रीहत्याय च प्रवाह्याय च नमः हिरण्याय च प्रवध्याय च नमः किंशनाय च क्षेनाय च नमः कवर्दिने च फलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः स्थल्याय च गेह्याय च नमः काट्याय च अक्वरेष्ठाय च नमो हृदयाय च वेश्याय च नमः पागुंसव्याय च रदस्याय च नमः शिष्याय च हर्त्याय च नमो लोप्याय च लप्याय च नमः ऊर्याय च शून्याय च नमः पन्याय च वर्णशज्याय च नमो प्रमाणाय चाभिघ्नते च नमः आख्यते च प्रख्यते च नमो वक्रिकेभ्यो देवानागोहृदयेभ्यो नमः विक्षीणकेभ्यो नमः विचिन्वत्केभ्यो नमः निर्हदेभ्यो नमः मीवत्केभ्यः